ऊर्जा साक्षरता प्रशिक्षणस्य 11तमाये मॉड्यूल् संख्याये स्वागतम्। सौर ऊर्जायाः विषये दुर्भावनाः इति। अतः एताम् अवधारणां स्थापयामः। सौरशक्तिविषये जनानां मध्ये किमर्थं दुर्भावनाः सन्ति, जनानां काः दुर्भावनाः सन्ति, तथा च अहम् आशासे यत् एतत् मॉड्यूल् माध्यमेन भवद्भ्यः सौर ऊर्जायाः उपयोगे किमपि संशयः वा दुर्भावना वा न भविष्यति। जनाः तदस्तीति भावयन्ति, समस्याः अस्ति इति जनाः चिन्तयन्ति। यथा सौरशक्त्यै वर्षर्तौ किं भविष्यति, जनानां मनसि बहु किमपि अस्ति यत् एवं भवति इति। तानि न सम्यक् सन्ति, किन्तु तेषां मनसि एवं सन्ति। अतः भवतः दृष्ट्या सौरशक्त्या सह सम्बद्धाः ताः समस्याः काः सन्ति, विरामं दत्त्वा चिन्तयन्तु। यत्किमपि भवन्तः समस्याः इति मन्यन्ते, सौरशक्तेः उपयोगेन सम्बद्धाः समस्याः सन्ति वा इति सूचीं कुर्वन्तु। तथा च एतत् मॉड्यूल् तान् सर्वान् विषयान् स्पष्टीकर्तुं समर्थः भवेत्। सामान्यतया एते एव सामान्याः दुर्भावनाः ये जनानां मनसि सन्ति। तथा जनाः सौरशक्तिः अतीव महार्घा इति मन्यन्ते। सौरशक्त्याः स्थापनार्थं स्थानस्य आवश्यकता वा क्षेत्रस्य आवश्यकता वा बहु इति जनाः मन्यन्ते। सौरशक्तेः स्थापनात् अत्यन्तं परिपालनस्य आवश्यकता भवति इति जनाः मन्यन्ते। वर्षऋतौ एतत् कार्यं न करोति इति जनाः चिन्तयन्ति। अपि च केचन जनाः सौरपटलानां कार्यक्षमता न्यूना इति मन्यन्ते। अन्ये च बहवः विषयाः भवितुम् अर्हन्ति, परन्तु अहं भवद्भ्यः अतीव आत्मविश्वासेन वदामि। अहमधुना 20 वर्षेभ्यः अधिकं कालम् अस्मिन् क्षेत्रे कार्यं कृतवान् अस्मि। तथा च एते सर्वे विषयाः ये अस्मिन् सूचौ उल्लिखिताः सन्ति ते केवलं भ्रान्तिः एव, ते सत्यविषयाः न सन्ति। एतत् न तत्त्वम्, यथार्थता भिन्ना अस्ति। तथा च अधुना सौर ऊर्जायाः स्वीकरणाय समाधानाय पक्षे बहु अधिका अस्ति। अहं किं कर्तुं प्रयतिष्ये, अहं भवन्तम् एकैकं बिन्दुं नीत्वा एतस्य समाधानं कर्तुं प्रयतिष्ये। तथा च भ्रान्तानां विषये स्पष्टीकरणार्थं सूचनां दास्यामि। समीचीनम्। अतः प्रथमतः आरम्भं कुर्मः। सौरशक्तिः महार्घा इति जनाः मन्यन्ते। किं भवन्तः अपि तत् अनुभवन्ति? सम्भवतः आम्। भवतः पुरतः कानिचन तथ्यानि स्थापयामि। सौरविद्युच्छक्तेः किं मूल्यं भवति? भवन्तः जानन्ति। भवन्तः एतत् ज्ञात्वा आश्चर्यचकिताः भविष्यन्ति यत् भारते बहवः राज्यसर्वकाराः सन्ति ये सौरशक्त्यै प्रति यूनिट् कृते 2-3 रूप्यकाणां मौल्याय विद्युच्छक्तिं क्रीणन्ति। तेषु बहवः। तथा च विद्युच्छक्तेः व्ययस्य विषयं वयं वदामः, तस्य मूल्यं वस्तुतः बहु अधिकम् अस्ति। न केवलं भारतस्य कृते सत्यम्, अपि तु अनेकेषु देशेषु सत्यं यत्र सौर आधारित विद्युच्छक्तेः व्ययः अंगाराधारित विद्युच्छक्तेः अपेक्षया सक्षमः अथवा न्यूनः अस्ति। पूर्वमेव अत एव च यदा सर्वकाराः विकासनं कुर्वन्ति तथा च ते प्रतिक्रोष्टेभ्यः सौरविद्युत् उत्पादकेभ्यः च सौरविद्युत् क्रीणन्ति, तथा विद्युत् व्ययः केवलं 2-3 रूप्यकाणि यावत् आगच्छति। अवश्यम् एतानि बैटरीरहितानि विद्युत् संस्थानानि विशालक्षमतायुक्तानि विद्युत् संस्थानानि सन्ति, कतिपयानि 100 मेगावाट्। परन्तु यदि भवान् बैटरी विना लघुचादस्य विद्युत् संस्थानं स्थापयति चेदपि तस्य मूल्यं 3-4 रूप्यकाणां मध्ये भवितुमर्हति। यदि भवान् स्वस्य सौरपटले बैटरी स्थापयति तर्हि विद्युत्व्ययः 5-7 रूप्यकाणि यावत् भवितुमर्हति, कदाचित् 8 रूप्यकाणि यावत्। एतत् प्रत्येकं यूनिट् व्ययः यस्य विषयमहं वदामि। किम् एतत् बहुमूल्यम् अस्ति वा? साधु वयं यत् विद्युत् व्ययं स्वगृहस्य कृते आन्तरिकरूपेण दास्यामः तत् प्रति यूनिट् इत्यस्य 5-7 रूप्यकाणि इव किञ्चिदस्ति। औद्यमिकसंस्थानानि प्रति यूनिट् प्रायः 7-10 रूप्यकाणि दापयन्ति। तुलनायां सौरविद्युच्छक्तेः व्ययः यथा अत्र द्रष्टुं शक्यते तथा बहु न्यूनः अस्ति। अत्र केचन उदाहरणानि सन्ति यत् सर्वकारः किं किं विकासनं प्राप्नोति। इकोनॉमिक टाइम्स इति पत्रिकायाः प्रतिवेदनानुसारं महाराष्ट्रे 2.74 रूप्यकाणि, हैदराबाद नगरे 1.99 रूप्यकाणि सौरशुल्कं, तथैव SECI इत्यस्य प्रतिक्रोशः 2 रूप्यकाणि। अहम् अतः यत् वक्तुम् इच्छामि तदस्ति यत् सर्वकारः 2-2.5 रूप्यकेषु विद्युत् क्रीणाति। अतीव दुर्लभः प्रकरणः सम्प्रति 3 रूप्यकेषु। अतः सौरविद्युच्छक्तेः अधुना मूल्यानि एवं सन्ति।
भवतः चादस्योपरि लघुप्रणाल्या सह स्थाप्यमाणे सति अपि सम्भवतः बैटरी इत्यनेन सह व्ययः अधिकः भविष्यति। 3, 4, 5, 6, 7 रूप्यकाणि यावत् भवतः वर्तमानविद्युद्देयकेन सह समं भविष्यति। यथार्थतः लाभः एव भविष्यति, यतोहि भवान् वायुमण्डलपरिवर्तनं न्यूनीकर्तुम् इच्छति। अङ्गाराम्लवायोः उत्सर्जनस्य उत्तरदायी भवान् न भविष्यति। भवन्तः समाधानस्य भागः भवितुं गच्छन्ति, न तु समस्यायाः, न पुनः प्रदूषणस्य भागः। अत एव च भवता सौरशक्तिः स्वीकर्तव्या। यथा मया पूर्वम् उक्तं, यतः भवन्तः अङ्गाराम्लवायोः उत्सर्जनाय योगदानं दातुं न इच्छन्ति, येन भवतः पुत्राः तेषां पुत्राः च दुःखं प्राप्नुयुः। अतः अग्रे अधुना स्थानस्य आवश्यकताम् अवलोकयामः। सौरशक्तिस्थापनार्थं यत् स्थानम् आवश्यकं तत् अतीव अधिकम् इति जनाः मन्यन्ते। साधु तत् वस्तुतः सत्यं नास्ति। तत्र बहवः जनाः सन्ति ये गणनाद्वारा दर्शितवन्तः, तथा च तत् अतीव सरलं गणना यत् भारतस्य कृते यदि भवान् 60 किलोमीटर् 100 किलोमीटर् मरुभूमौ सौरपटलं स्थापयति, मरुभूमिस्थाने 60 किलोमीटर् 100 किलोमीटर् प्रदेशे देशस्य सर्वाः आवश्यकताः पूरयितुं भवन्तः पर्याप्तं विद्युत् उत्पादनं करिष्यन्ति। एतद् दर्शयति यत् जनाः यथार्थतया यत् भावयन्ति तस्यापेक्षया वास्तविकक्षेत्रस्य आवश्यकताः अत्यल्पाः सन्ति। मया पूर्वमेव भवद्भ्यः मॉड्यूल् मध्ये स्थानस्य आवश्यकतायाः गणनायाः अंगुष्ठनियमः दर्शितः। यथा यदि भवतः मासिकविद्युत् आवश्यकता 100 यूनिट् भवति तर्हि भवतः क्षेत्रस्य आवश्यकता 100 स्क्वेर् फीट् भवति। यदि भवतः मासिकविद्युत् आवश्यकता 200 यूनिट् अस्ति तर्हि आवश्यकं क्षेत्रफलं 200 स्क्वेर् फीट् अस्ति। तथा 200 स्क्वेर् फीट्, 300 स्क्वेर् फीट्, 400 स्क्वेर् फीट्, किं तत् वस्तुतः विशालं क्षेत्रमस्ति? नैव। प्रत्येकं गृहे छादस्योपरि एतादृशं क्षेत्रं भवत्येव। वस्तुतः मम विशिष्टम् उदाहरणं स्लम् वसतिषु अपि जनानां कृते एतावच्छादस्य क्षेत्रं भवत्येव। अतः क्षेत्रं वस्तुतः समस्या नास्ति। प्रत्येकं गृहे पर्याप्तं छादक्षेत्रं भविष्यति यत् भवतः सर्वाः विद्युत् आवश्यकताः पूरयितुं शक्नोति। अवश्यं यदा वयं 20 तलस्य भवने, 52 तलस्य भवने, 30 तलस्य भवने निवसन्तः स्मः तदा भिन्नः प्रकरणः अस्ति। परन्तु यावत् भवन्तः भूमियुते द्वितलयुतभवने, भूमियुते त्रितलयुतभवने निवसन्ति तावत् तत्रैव स्थानीयरूपेण भवतः सर्वस्याः ऊर्जायाः आवश्यकताः पूरयितुं पर्याप्तं क्षेत्रं सर्वदा भविष्यति। यदि न तर्हि अन्यत्र जनयितुम् आयातं कर्तुं च उपायाः सन्ति। तत्र सर्वकारस्य नीतयः सन्ति। यदि भवतः उद्यमे पर्याप्तं क्षेत्रं नास्ति तर्हि भवन्तः अन्यत्र जननं कृत्वा भवतः उद्यमस्थानम् आनयित्वा उपयोगं कर्तुं शक्यते। तदपि सम्भवति। एवं रीत्या क्षेत्रस्य आवश्यकता सौर ऊर्जायाः उपयोगाय न बाधते। अग्रिमः विषयः जनाः अनुभवन्ति। जनाः बहुवारं प्रश्नान् पृच्छन्ति यत् अस्य बहुपरिपालनस्य आवश्यकता वर्तते। सौरपटलानां कृते बहुपरिपालनस्य आवश्यकता भवति। साधु तत् वस्तुतः वास्तवतः महती भ्रान्तिः वर्तते। मम प्रतिप्रश्नः अस्ति यत् भवतः उत्पीठिकायाः किं परिपालनम् आवश्यकं? किमपि नास्ति। भवता केवलं तस्य शोधनं करणीयं। किमर्थं? यतः उत्पीठिकायाः चलद्भागः नास्ति। यत्र भवतः वाहनेत्यादयः चलद्भागयुताः सन्ति तत्र भवतः परिपालनम् आवश्यकम्। यतः तस्य तैलस्य आवश्यकता अस्ति, तस्य स्नेहस्य आवश्यकता अस्ति। परन्तु सौरपटलानां सन्दर्भे चलद्भागः नास्ति। तथा यदि चलद्भागः नास्ति तर्हि तैलनं नास्ति, स्नेहनं नास्ति, किमपि नास्ति। तस्य फलस्वरूपं सौरपटलस्य सन्दर्भे भवद्भिः एकमात्रं परिपालनं कर्तव्यं यत् केवलं तस्य धूलिः शोधनीया, जलेन च केवलं स्वच्छं करणीयं। तथा यदि भवान् पूर्वमेव युष्माकं गृहस्य शोधनार्थं प्रयुक्तः अस्ति, वयं पूर्वमेव वाहनस्य स्वच्छतायै अस्माकं वाहनस्य वा अन्यस्य वा वाहनस्य स्वच्छतायै प्रयुक्ताः स्मः, तर्हि वयं तस्य शोधनार्थम् अपि प्रयुक्ताः स्मः। अतः गृहस्य कृते विद्युत् अपि अतीव महत्त्वपूर्णा अस्ति। नियमितरूपेण सौरपटलानां स्वच्छतां किमर्थं न कुर्मः? तदित्थं केवलं स्वच्छता आवश्यकी भवति। सौरशक्तिविषये अग्रिमः भ्रमः अस्ति यत् वर्षा ऋतौ विद्युत् न जनयिष्यति इति। साधु तत् सर्वथा सम्यक् नास्ति। सौरविकिरणदत्तांशस्य आधारेण यत् सर्वकारीयस्थानानि पर्यावरणविज्ञानस्थानानि दीर्घकालं यावत् मापनं कुर्वन्ति, एतत् अभिलेखं यत् वर्षऋतौ अपि सौरविकिरणस्य परिमाणं प्रायः 60–80% यावत् एव तिष्ठति। सामान्यसमयस्य 60–80% यावत्। वर्षऋतौ अद्यापि 60–80% विद्युत् उत्पादनं भवितुम् अर्हति इत्यस्य अर्थः किम्?
यथा यदि भवान् वास्तवमेव वर्षर्तौ विकिरणस्य हानेः क्षतिपूर्तिं कर्तुम् इच्छति तर्हि भवान् किं कर्तुं शक्नोति यत् भवान् स्वस्य पटलक्षमताम् अन्येन केवलं 20-30% वर्धयितुं शक्नोति। सौरपटलानि न्यूनमूल्यानि अभवन्। अहं वदामि यत् वर्षर्तौ अपि उत्पादनं 60-80% यावत् भविष्यति इति। तथा च यदि भवान् 100% उत्पादनम् इच्छति तर्हि भवता यत् कर्तव्यम् अस्ति भवतः यः विन्यासः कृतः तस्मिन् अन्यानि 20-30% पटलानि योजयन्तु येन वर्षर्तौ अपि भवान् 100% ऊर्जायाः आवश्यकतां जनयति। तथा च इदानीं बहूनि उदाहरणानि सन्ति ये जगति विद्यन्ते यत्र भवनानि परिसराणि च विना विद्युत् संयोजनं प्रचलन्ति। एतादृशम् एकम् उदाहरणं मध्यप्रदेशे बीकनगौन नगरस्य एजुकेशन पार्क इति विद्यालयः अस्ति यत्र विगत 10 वर्षेभ्यः विना किमपि ग्रिड संयोजनं 14 एकड़ परिसरं प्रचलति। कथं वर्षर्तावपि सर्वाः विद्युत् आवश्यकताः पूर्णाः भवेदिति मत्वा तथैव अस्य विन्यासः कृतः अस्ति। अतः इदं सम्भवति इतः परं बाधकं न भवितुमर्हति। वर्षर्तौ पुनः बाधकः न भवेत्। सम्यक् कदाचित् केचन जनाः सौरप्रौद्योगिकी कुशलं नास्ति इति मन्यन्ते। सौर ऊर्जायाः स्वीकरणाय अस्माभिः अधिकदक्षता 100% वर्धयितव्या। साधु प्रथमः अहं वदामि यत् वयं कार्यक्षमतां विचार्य अस्माकं नित्यजीवने कार्याणि न कुर्मः। किं वयं कार्यक्षमतां विचार्य शीतलकं क्रीणीमः? किं वयं कार्यक्षमतां कारकमिति मत्वा अस्माकं वाहनं क्रीणीमः? किं वयं कार्यक्षमतां विचार्य अस्माकं माइक्रोवेव् इत्यादीनि उपकरणानि क्रीणीमः? न। एकः उपयोक्ता इति नाम्ना वयं सौरपटलस्य कार्यक्षमतायाः विषये चिन्तां न कुर्मः। अस्माभिः कार्यक्षमतायाः विषये चिन्ता न कर्तव्या। पूर्वमेव विभिन्नेषु मानदण्डेषु विशेषतः तस्य लेखानुरूप्यव्ययस्य गणना कृता। तथापि उदाहरणं दातुम् इच्छामि। यदि भवान् अंगार आधारित विद्युत् विषये आरम्भात् अन्ते यावत् विचारयति अर्थात् अंगारस्य खननार्थं, परिवहनार्थं, बाष्पस्य जननार्थं, टर्बाइन चालनार्थं, ट्रान्स्फार्मर द्वारा वितरणार्थं च समग्र प्रक्रियानुसारम् अंगारस्य उपयोगेन विद्युत् उत्पादनस्य समग्र दक्षता केवलं प्रायः 8-10% यावत् भवति। तावत् प्रतिशतम् ऊर्जा अंगारात् उपयुज्यते। अंगारस्य केवलं 8-10% यावत् ऊर्जायाः उपयोगः भवति। तथा यदि अहं वदामि यत् अद्य सौर मॉड्यूल दक्षता वाणिज्य मॉड्यूल दक्षता 16-18% यावत् अस्त्येव। तथा च केचन उच्च प्रौद्योगिक्याम् 18-20% कार्यक्षमता दृष्टा तथा प्रयोगशालायां 26% पर्यन्तं। किमिदं न्यूनमस्ति वा? नैव। वस्तुतः सौर प्रौद्योगिकी सौर मॉड्यूल अत्यंत उन्नत सौर प्रौद्योगिकीषु अन्यतमः अस्ति। किमर्थम्? आदर्श दक्षता 30% भवति। वयम् आदर्श दक्षतायाः अतीव समीपे स्मः। अतः एतानि अतीव उन्नत तंत्रज्ञानानि तथा च वाणिज्यिकरूपेण उपलब्धाः मॉड्यूल्स् अपि अतीव उन्नत तंत्रज्ञानयुतानि सन्ति। सम्यक् तदेवम्। अत आशासे यत् भवतः सर्वे संशयाः वर्षाकालविषये, व्ययस्य विषये, छादस्य विषये, कार्यक्षमतायाः विषये, परिपालनस्य विषये च स्पष्टाः। अतः सौरशक्तिविषये एताः सर्वाः दुर्भावनाः निवार्य भवन्तः तद्विषये किं चिन्तयन्ति? भवन्तः तस्य विषये उत्तमम् अनुभवन्ति वा? भवन्तः कथञ्चिदपि तद्विषये न चिन्तयन्ति वा? आशासे यत् एतस्याः सर्वस्याः दुर्भावनायाः स्पष्टीकरणानन्तरम् अद्य अस्माभिः ऊर्जायाः उत्पादनं कर्तव्यं। तथा च तत् भवन्तं सौर ऊर्जायाः स्वीकरणस्य दिशि एकं पदं स्थापयितुं साहाय्यं करिष्यति। एतत् व्याख्यानं स्पोकन् ट्युटोरियल् टीम् IIT बॉम्बे इत्यनेन अनुवादितं डब् च कृतम् अस्ति। धन्यवादाः।